तत्र एकदा मकरः सः तत्र आगतः। पश्यामः किं भवति। मम अतिथिः अस्ति। अहं भवन्तं मधुराणि जादुफलानि खादितुं ददामि। हे बालकः, धन्यवादः। फलानि बहु रुचिकराणि सन्ति। अथवा साधु इदमुच्यते, प्रियो वा यदि वा द्वेष्यो मूर्खो वा यदि पंडितः। प्रियो वा यदि वा द्वेष्यो मूर्खो वा यदि पंडितः। वैश्वदेवान्तमापन्नः सोऽदितिः स्वर्गसंक्रमः। वैश्वदेवान्तमापन्नः सोऽदितिः स्वर्गसंक्रमः। न पृच्छं वर्णं गोत्रं न च विद्यां कुलं न च। न पृच्छं वर्णं गोत्रं न च विद्यां कुलं न च। अतिथिं वैश्वदेवान्ते श्राद्धे च मनुरब्रवीत्। अदितिं वैश्वदेवान्ते श्राद्धे च मनुरब्रवीत्।